सङ्गीतनादरसपानघनार्द्रदेहां नेत्रारविन्दकरुणामृतवाहिनीं तां रक्तारविन्दविनिवेशितवामपादां श्यामां मतङ्गतनयां मनसा स्मरामि। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। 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 ऐं क्लीं
श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं
श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। ऐं क्लीं श्रीराजमातङ्गीश्वर्यै नमः। सङ्गीतनादरसपानघनार्द्रदेहां नेत्रारविन्दकरुणामृतवाहिनीं तां रक्तारविन्दविनिवेशितवामपादां श्यामां मतङ्गतनयां मनसा स्मरामि।